ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधरुजये गोपवधूटेतुकूलचोराय तस्मै कृष्णाय नमः। संसारमहीर्भस्य बीजाय चूडामणीकृतभिर्बलयीकृतवासुकी भवो भवतु भव्याय लीलाताण्डवपण्डितः लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधं भारद्वाजकलां विधुमुख श्रीगौरवास्याम्बुजात् ज्ञात्तवाशेषमतं मितेन वतसा सिद्धान्तमुक्तावली गूढार्थां स्तनुते यथामति महादेवः परेषां मुदे। द्वन्द्वे एव एतावता पदार्थयोः मध्ये भेदे सति द्वन्द्वः इति आगतं। चार्थे द्वन्द्वः इत्यनेनापि तदेव अभिप्रेतम् इति उक्तम्। इदानीम् अत्र दिनकर्यां केचित्तु इति किमपि एकम् अन्यत् मतम् अत्र उपस्थाप्यते। तैः किमुच्यते इत्युक्तौ पदार्थभेदात् केचित्तु पदार्थत्वं पदजन्यप्रतीति विषयत्वम् इति। नाम पदार्थभेदात् इत्युक्तं खलु। तर्हि पदार्थत्वं नाम किम् इति चेत् पदजन्यप्रतीति विषयत्वम्। इदानीं पदजन्यप्रतीतौ नाम पदजन्यपदार्थोपस्थितौ कः विषयः भवति? पदार्थोपि विषयः भवति, पदार्थतावच्छेदकमपि विषयः भवति। नाम घटः अपि विषयः भवति, घटपदजन्यप्रतीतौ घटत्वमपि विषयः भवति। तर्हि पदार्थत्वं घटपदार्थत्वं नाम घटपदजन्यबोधविषयत्वं प्रतीतिविषयत्वं यथा घटे तदा घटत्वे अपि। तर्हि पदार्थतावच्छेदकमपि पदार्थः एव। तर्हि तत्र पदार्थभेदे सति इत्यस्य पदार्थतावच्छेदकभेदे सति इत्यप्यर्थः वर्णयितुं शक्यते। इदं सर्वं किमर्थं स्वीकरोति इत्युक्तौ घट नीलघटयोरभेदः इत्यत्र पदार्थस्य तावत् तत्र भेदः नास्ति खलु इति कथं वा द्वन्द्वः इत्युक्तौ तत्र लक्षणा स्वीकर्तव्या इत्युक्तं। नीलपदस्य नीलत्वे घटपदस्य घटत्वे इति लक्षणा स्वीकर्तव्या। अतः तत्र पदार्थयोः भेदः सम्पाद्यते। अभेदस्तु आश्रयाभेदम् अभिप्रेत्य। अभेदः तर्हि कथं? नीलपदस्य नीलत्वं घटपदस्य घटत्वं चेत् अभेदः इति अभेदस्य विधानं कथं सम्भवति इति चेत् तत्र अभेदस्तु आश्रयाभेदम् उद्दिश्य आश्रयाभेदम् अभिप्रेत्य इति उक्तम्। केचित्तु इत्यादिना यत् प्रतिपाद्यते तैः किम् उच्यते इत्युक्तौ पदार्थभेदे सति इत्येव अर्थवर्णनं भवतु। तत् क्वचित् पदार्थभेदे सति द्वन्द्वः, क्वचित् पदार्थतावच्छेदकभेदे सति द्वन्द्वः इत्यर्थः भवतु। तर्हि यत्र रामकृष्णौ इत्यादि स्थलेषु तु पदार्थयोरेव भेदः, रामः भिन्नः कृष्णः भिन्नः इति कृत्वा तत्र द्वन्द्वः। नीलघटयोरभेदः इत्यत्र तावत् पदार्थयोः भेदाभावेपि पदार्थतावच्छेदकभेदे सति तत्र द्वन्द्वः इति भवतु। अतः उभयत्वम् उभयत्रापि उपपद्यते इति एतेषाम् अभिप्रायः। केचित्तु पदार्थत्वं पदजन्यप्रतीतिविषयत्वं तथा च क्वचित् पदार्थभेदात् क्वचित् पदार्थतावच्छेदकभेदात् द्वन्द्वः प्रकृते च। नाम नीलघटयोरभेदः इत्यत्र च नीलत्वघटत्वयोः पदार्थतावच्छेदकयोर्भेदात् द्वन्द्वः। अवगतम्? इदानीं किमुच्यते? एतावत्पर्यन्तम् एकरीत्या अर्थवर्णनम्। अस्तु वा इत्यनेन किमुच्यते? तथा मास्तु। इदानीं तर्हि किं जातं? पदार्थभेदे वा पदार्थतावच्छेदकभेदे वा द्वन्द्वः इति खलु अस्ति। द्वेधा किमर्थं? सर्वत्र पदार्थतावच्छेदकभेदे द्वन्द्वः इति भवतु। रामकृष्णौ इत्यत्रापि रामत्वं कृष्णत्वं भिन्नमेव। तर्हि यत्र पदार्थभेदः तत्रापि पदार्थतावच्छेदकभेदः अस्ति एव। यत्र तु पदार्थतावच्छेदकभेदः तदेव खलु उच्यते। तर्हि एवं रीत्या द्वेधा वर्णनं नापेक्षते। सर्वत्र पदार्थतावच्छेदकभेदे द्वन्द्वः भवतु इति उच्यते। अस्तु वा? पदार्थतावच्छेदकभेदे एव द्वन्द्वः एव इत्यनेन किमुच्यते? पदार्थभेदे द्वन्द्वः इति न, पदार्थतावच्छेदकस्य भेदे एव द्वन्द्वः इति भवतु इति। तर्हि अत्र कः क्लेशः भवति? एवं रूपेण स्वीक्रियते चेत् स्वरूपाणाम् एकशेष एकविभक्तौ इति एकशेषविधायकं सूत्रम्। इदं कुत्र भवति इत्युक्तौ
द्विवचन बहुवचन स्थलयोः इदानीं पुस्तकस्य द्विवचनस्थले कथमस्ति घटश्च घटश्च घटौ घटश्च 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 घटाः इति पुस्तकस्य एकशेषः न क्रियते चेत् किं भवति घट घटौ घट घट घटाः इति भवेत् यत्र यत्र क्वापि बहुवचनं तत् दश घटाः भवन्ति चेत् घट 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 घटाः इति भवेत् अतः किं क्रियते सरूपाणाम् एकः एव शिष्यते एकविभक्तौ एकस्यां विभक्तौ अभिप्रेते सरूपाः ये भवन्ति तेषु एकः एव शिष्यति इत्यभिप्रायः इदानीं यदि पदार्थतावच्छेदकभेदे एव द्वन्द्वः पदार्थभेदे द्वन्द्वः इति न इदानीं कथं भवति वस्तुगत्या पदार्थभेदे द्वन्द्वः इति यदि स्वीक्रियते अयं घटः भिन्नः तद्घटः भिन्नः अतः तत्र द्वन्द्वस्य प्रसक्तिरस्ति प्रसक्तौ सत्यामेव तस्य अपवादरूपेण एकशेषः घटघटौ इति प्राप्तं तस्य वारणम् एकशेषेण एकः एव शिष्यति इत्यनेन भवति तर्हि सरूपाणाम् एकशेष एकविभक्तौ इति सूत्रस्य प्रवृत्तिः कदा द्वन्द्वस्य प्रवृत्तौ सत्यामेव द्वन्द्वस्य प्रवृत्तौ सत्यामेव अस्य सूत्रस्य प्रवृत्तिर्भवति इति स्थितिः इदानीं पदार्थतावच्छेदकभेदे एव द्वन्द्वः इति यदि सार्थे द्वन्द्वः इत्यनेन अर्थः स्वीक्रियते तर्हि किं भवति दशघटाः वा भवन्तु शतघटाः वा भवन्तु पदार्थतावच्छेदकं घटत्वं तु एकमेव तत्र भेदः नास्ति तर्हि पदार्थतावच्छेदकभेदे द्वन्द्वः इति द्वन्द्वस्य प्रसक्तिरेव तत्र नास्ति द्वन्द्वस्य प्रसक्त्यभावे एकशेषस्य प्रसक्तिः कथम् इदमुच्यते न चैवं घटाः इत्यादौ द्वन्द्वस्य अप्रसक्तत्वेन तदपवादकः स्वरूप एकशेषः न स्यात् इति वाच्यम् इष्टापत्तेः मास्तु केन उक्तं तत्र एकशेषः द्वन्द्वः एकशेषः इत्यादिकं तर्हि द्वित्वं बहुत्वं कथं तत्सर्वं भवति एवं खलु यतः द्वित्वम् अभिप्रेत्यैव घटौ बहुत्वम् अभिप्रेत्य घटाः इति तर्हि तत्र नाना घटाः भवन्ति चेत् तत्र द्वन्द्वस्य प्रसक्तिरस्ति एव खलु इत्यादिकं भवति तर्हि तत्र कथम् उपपाद्यते तत्र घटपदोपस्थापितेषु बहुत्वान्वयादेव बहुघटबोधसम्भवात् इदानीम् अत्र त्रयः घटाः सन्ति वा दश घटाः सन्ति वा इत्यादिकम् अप्रसक्तं वर्तते बहुत्वं तृतीया विभक्तेरर्थः द्विवचनस्य द्वित्वं संख्या अर्थः घटौ इत्यनेन किम् अभिप्रेतं तत्र द्वन्द्वं प्रसज्य तदुत्तरं तस्य अपवादकरूपेण एकशेषप्रसक्त्युत्तरं द्वित्वविशिष्टघटानां बोधः भवति इति किमपि नास्ति तत्र द्वन्द्वस्य प्रसक्तिरेव नास्ति द्वन्द्वस्य च अप्रसक्त्या एकशेषस्यापि प्रसक्तिरेव नास्ति तर्हि बोधः कथं भवति इत्युक्तौ किं बोधः तत्र अभिप्रेतः द्वित्वविशिष्टघटबोधः अभिप्रेतः स तु भवत्येव द्वित्वरूपया संख्या अस्ति द्विवचनस्य अर्थः तस्य तु घटे अन्वयः भवति एवं बहुत्वस्यापि तर्हि बहुत्वविशिष्टघटबोधो वा द्वित्वविशिष्टघटबोधो वा उपपद्यते तत्र द्वन्द्वस्य एकशेषस्य वा तत्र अपेक्षा एव नास्ति इति तर्हि तदुत्तरम् एकः अन्यः नियमः अस्ति तस्य कथं वा स्यात् इति तत्र अभिप्रायः तर्हि इदानीम् अन्यः कश्चित् क्लेशः भवेत् इति अभिप्रायः एकः नियमः अस्ति सकृदुच्चरितः शब्दः सकृदेव अर्थं गमयति इति तर्हि अत्र सकृत् नाम एकवारम् उच्चरितः यः शब्दः सः एकमेव अर्थं गमयति इति साधारणतः तस्य अर्थः अत्र एकः अर्थः नाम एकत्वं संख्या इति स्वीकृत्य आक्षेपः सकृदित्य
तर्हि तत्र आक्षेपः कथं भवेत् इत्युक्तौ यदि घटाः इत्यत्र नानाघटाः एव बोध्यन्ते इति वक्ष्यते, नानाघटानां सकृदुच्चरितेन घटपदेन उपस्थितिः न भवति। एकवारं घटः उच्चरितश्चेत् एकः एव घटः उपस्थापितो भवति। तर्हि दशघटानाम् उपस्थापने नाम दशघटाविषयकबोधः अभिप्रेतश्चेत् दशवारं घटशब्दस्य प्रयोगः कर्तव्यः। तदानीं द्वन्द्वस्य प्रसक्तिः तस्य अपवादकत्वेन च एकशेषम् आगच्छति, तदुत्तरमेव दशघटानां तत्र बोधो भवति। अतः यदि द्वन्द्वम् एकशेषं च न अङ्गीक्रियते घटाः इत्यत्र घटौ इत्यत्र वा, तत्र नानाघटानां बोधः न स्यात्। किमर्थं? सकृदुच्चरितः इत्यादि नियमस्य बोधापत्ते नाम तत्र नियमः सकृदुच्चरितः इत्यादि नियमस्य तत्र बाधः स्यात् इति उक्तम् इति अभिप्रायः। तर्हि समाधानं किम् इत्युक्तौ सकृदुच्चरितः इत्यादि व्युत्पत्तौ मानाभावात् तत्र प्रमाणं नास्ति। तत् किमर्थम् अङ्गीकर्तव्यं? तथा तस्य प्रमाणं नास्ति इति। तर्हि एवं चेत् भवतु सकृदुच्चरितः इति नियमम् अन्यत्र एकवारं स्थापयामः। यदि एकसे द्वन्द्वस्य प्रसक्तिरेव नास्ति तत्र, तदुत्तरम् एकशेषस्य च प्रसक्तिरेव नास्ति द्विवचन बहुवचनस्थले इति यद्युच्यते, तर्हि स्वरूपाणाम् एकशेष एकविभक्तौ इति एकशेषविधायकस्य सूत्रस्यैव वैयर्थ्यं स्यात् इति आशंका स्यात्। अतः किमुच्यते? तस्य तु अन्यत्र सार्थक्यम् अस्ति। कुत्र? स्वरूपैकशेषविधेः हरि इत्यादौ सार्थकत्वात्। नाम हरिपदे नाम हरि इति शब्दस्य हरिशब्दस्य बहवः अर्थाः सन्ति, नानार्थकः सः शब्दः। तर्हि सिंह विष्णुवादिबोधकः हरि इति प्रयोगः कृतः। तत्र एकः हरिशब्दः सिंह किं विवक्षया, द्वितीयः हरिशब्दः विष्णुविवक्षया च उच्चारितः। तदानीं द्वन्द्वस्य प्रसक्तिरस्ति। तादृशद्वन्द्वप्रसक्त्या तत्र पुनः तदपवादकत्वेन एकशेषविधिः प्रसज्यते। अतः प्रवर्तते इत्यतः एकशेषविधेः सार्थक्यम् अस्ति इत्यतः स्वरूपाणाम् एकशेष एकविभक्तौ इत्यस्य वैयर्थ्यापत्तिस्तु नास्ति इति उच्यते। स्वरूपैकशेषविधेः हरि इत्यादौ सार्थकत्वात्। एवमेव एवमेव सकृदुच्चरितः शब्दः सकृदेव अर्थं गमयति इति नियमस्यापि भवतु सार्थक्यम् एकत्र स्वीकुर्मः। कुत्र इत्युक्तौ यदा सैन्धवशब्दः प्रयुक्तः तदा एकवारं सैन्धवशब्दप्रयोगे सति एकः एव अन्यतरः लवणं वा भवतु अश्वो वा भवतु एकस्यैव बोधो भवतु इति नियमम् उपपादयितुम् अथवा समर्थयितुम्। अन्यथा किं भवति? सकृदुच्चरितः शब्दः सकृदेव अर्थं गमयति इति नियमः यदि न स्यात्, एकवारम् उच्चरितः यः सैन्धवशब्दः तेन एकवारोच्चरितेन सैन्धवशब्देन लवणाश्वयोः उभयोरपि बोधः स्यात्। सकृदेव अर्थः तत्र प्रतिपादितो भवेदिति न नियमः इति कृत्वा बहूनामर्थानां तत्र अनेक अर्थानां तत्र बोधः स्यात् इत्यापत्त्यवारणार्थं सकृदुच्चरितः इति शब्दस्य इति नियमस्य इदं भवतु किं सार्थकं भवतु, तत् सार्थकं भवतु नियमः। किन्तु सकृत् इति पदार्थः सकृदुच्चरितः शब्दः सकृत् अर्थं गमयति इत्यस्य सकृत्वं कुत्र अन्वेति इति इत्यत्र किञ्चित् तत्र किं नियमनं क्रियते। सकृदेव अर्थं गमयति इति अर्थेन पदार्थतावच्छेदक वृत्तौ इति वृत्तिर्नाम शक्तिलक्षणानि तरतु। तर्हि तदेव उच्यते सकृत् इत्यादि व्युत्पत्ति अस्तु वा सकृत् इत्यादि व्युत्पत्तिः। किमर्थं? सैन्धव शब्दादि प्रयोगे सति लवणाश्वयोरुभयोरपि बोधवारणार्थं सकृदुच्चरित इत्यादि नियमस्य अंगीकारः भवतु। परन्तु सकृत् इति अर्थ पदार्थैकदेशे वृत्तौ विशेषणम्। अर्थ पदार्थैक पदार्थः नाम किम्?
पद वृत्तिसहकृत पदज्ञानजन्य पदार्थः एव अर्थः इत्यभिप्रेतः। तर्हि पदार्थस्य पदार्थता अवच्छेदकं वृत्तिरपि भवति। तर्हि वृत्तौ तद्विशेषणं नाम एकविध वृत्त्या यः पदार्थः उपस्थाप्यते तादृशः अर्थः एव एकवारम् उच्चरितं शब्दः उपस्थापयति। तर्हि सकृत् एकवारम् उच्चरित सैन्धवपदात् एकशक्तिं स्वीकृत्य वृत्तिर्नाम तत्र शक्तिरपि सम्भवति लक्षणा। तर्हि एकविधशक्तिमाश्रित्य तत् ज्ञानसहकृत उपस्थितः यः पदार्थः लवणं वा भवेत् अश्वो वा भवेत् उभयमपि तु न भवति। यतः लवणे अश्वे च विभिन्ना एव शक्तिः अस्ति। एका एव शक्तिः उभयत्र नास्ति, विभिन्ना एव शक्तिरस्ति इत्यतः एकः एव अर्थः लवणं वा अश्वो वा भवतु तस्य बोधो भवति इति तस्य अभिप्रायः। अतः सकृत् इत्यादि व्युत्पत्तेः अपि नियमस्यापि भङ्गं किमपि नास्ति, भङ्गः किमपि नास्ति। वस्तुतः इत्यादिना अत्र किमुच्यते, वस्तुतः इत्यादिना वस्तुगत्या इदानीम् एकविध शक्तिज्ञानसहकारेण इति शक्तौ तत् वृत्तौ तत् स्वीकृतं खलु। यदि वृत्तौ स्वीक्रियते चेत् अन्यः कदाचित् कश्चन क्लेशः स्यात्। यत्र हरयः तिष्ठन्ति इति प्रयोगः, हरिशब्दः तत्र हरयः इत्यत्र द्वन्द्वम् एकशेषश्च अभवत्। द्वन्द्व नाम हरिशब्दः सिंह विष्णु कपि विवक्षया प्रयुक्तः। तर्हि हरयस्तिष्ठन्ति इत्युक्तौ अर्थः कः? सिंह विष्णु कपयः तिष्ठन्ति इति अर्थः, इति अभिप्रायः सिंह विष्णु कपयः। यदि एवं हरिशब्दस्य सिंहे विष्णौ कपौ च एका एव शक्तिर्नास्ति, नाना एव शक्तयः सन्ति, विभिन्नाः एव शक्तयः सन्ति। तर्हि यदि सकृत् इति विशेषणं वृत्तौ यदि विशेषणं स्यात् तर्हि एकविध शक्तिज्ञानसहकृत पदार्थ उपस्थापित पदार्थः एव बोध्यते इति अभिप्रायः यदि स्यात् तर्हि हरयस्तिष्ठन्ति इति सकृदुच्चरित हरिशब्देन नाना शक्तिज्ञानसहकृत पदार्थो उपस्थित पदार्थानां शाब्दबोधो भवति सिंह विष्णु कपीनाम्। अतः अत्र सकृत् इति बोधे विशेषणम्, अर्थे अपि न वृत्तौ अपि न, किन्तु बोधे विशेषणम्। तर्हि वस्तुतः बोधविशेषणमेव तदिति। तथा च एकपदज्ञानात् एकः एव शाब्दबोधः। तर्हि सकृदुच्चरितः शब्दः सकृदेव अर्थं गमयति इत्यस्य अर्थः कः? एकपदज्ञानात् एकः एव शाब्दबोधः, न तु क्रमिकशाब्दबोधद्वयम् इत्येव तत्र तस्य नाम नियमस्य पर्यवसानम्। अतः न कोऽपि तत्र क्लेशः अस्ति इति अन्ततो गत्वा आगतम्। इति आगतम्। अतः इति एवं रीत्या केचित् इत्यादि ग्रन्थेन तत्र किञ्चित् पदार्थतावच्छेदकभेदे अपि द्वन्द्वः इति पदार्थतावच्छेदकभेदे एव द्वन्द्वः इति तत्र उपस्थापितम्, इदं सुष्ठु उपस्थापितं भवति इति अभिप्रेत्य उच्यते। अत्रैव स्थापयामः। अत्र किञ्चित् किं भ्रामकं भवति इतस्ततः अस्तु वा तद्वा इति। अतः किञ्चित् सावधानतया किमर्थम् अस्तु वा इति अङ्गीकृतं मानाभावात् इष्टापत्तिः इत्यादिकम् उक्त्वापि पुनः तत् किमर्थम् इत्युक्तौ तत्र किञ्चित् गमकम् उक्तं, तद् मया उक्तम्। अन्यथा तद् रामरुद्र्यामपि उपलभ्यते। तत् किञ्चित् मनसि संस्थाप्य द्रष्टव्यं सर्वम्, अन्यथा बहु कन्फ्यूजन् भवति। तर्हि अत्रैव स्थापयामः।